श्री गुरुभ्यो नमः। परिभाषेन्दु शेखर ग्रंथे गौणमुख्ययोः मुख्ये कार्य संप्रत्ययः इति परिभाषां पठन्तः स्मः। तत्र इतः पूर्वं अग्निशोमो मानवकौ इति विषये विचारः प्रस्तुतः। तत्र गांपाठके इत्यादौ मुख्य गोपदार्थस्य पाठनकर्मत्व असंभवेन विभक्त्युत्पत्तिवेलायां प्रयोक्तुभिः गौणार्थत्वस्य प्रतीतावपि अपदस्य अप्रयोगेण बोद्धृभिः सर्वत्र पदस्यैव गौणार्थकत्वस्य ग्रहेण अत्वं त्वं संपद्यते अमहान् महान् भूतः त्वद्भवति इत्यादि भाष्य प्रयोगे त्वाद्यादेश दीर्घादीनां करणेन च अस्य न्यायस्य पदकार्यविषयत्वमेव उचितम्। इतः पूर्वम् अयं न्यायः गौणमुख्ययोः मुख्ये कार्यसंप्रत्ययः इति न्यायः पदकार्यविषयकः इत्युक्तम्। पदकार्य विषये एव इयं परिभाषा प्रवर्तते इति उक्तम्। तत्र एकं कारणम् उक्तं, यदा एकं परिनिष्ठितं पदं प्रयुज्यते तदानीं पदान्तरेण साकं यदा प्रयुज्यते तदानीमेव अनुपपत्तिः भवति। अस्य पदस्य एतत् पदार्थस्य पदान्तरार्थस्य च अन्वय अनुपपत्तिः भवति अथवा तात्पर्य अनुपपत्तिः भवति। प्रथमम् अन्वय अनुपपत्तिः, तदनन्तरं तात्पर्य अनुपपत्तिः। एवञ्च अनुपपत्तिज्ञानं भवति, तदनन्तरमेव लक्षणायाः अवसरः। लक्षणया एकस्य अर्थस्य प्राप्तिः, तद्वत् मुख्यार्थस्यापि प्राप्तिः। तदानीमेव मुख्यार्थ गौणार्थयोः मध्ये मुख्यार्थः ग्राह्यः इति न्यायः प्राप्नोति। इत्युक्ते निष्पन्नस्य पदस्य परिनिष्ठितस्य पदस्य पदान्तरेण साकं यदा प्रयोगः तदानीमेव अस्याः परिभाषायाः अवसरः इति कारणात्, प्रवृत्ति अवसरः इति कारणात् पदकार्यविषये एव इयं परिभाषा प्रवर्तते इति बहु उक्तम्। परन्तु इदानीम् अयं वादः कथमस्ति इत्युक्ते, यद्यपि बोद्धा परिनिष्ठितस्य पदस्य पदान्तरेण साकं प्रयोगसमये एव लक्ष्यार्थं जानाति, तदानीमेव बोद्धुः तावत् लक्ष्यार्थस्य प्रसक्तिः विद्यते। तथापि प्रयोक्ता प्रथममेव जानाति। कथम् इत्युक्ते, गां पाठय इति प्रयोक्ता इतः परं तावत् प्रयोक्तव्यं। यदा तावत् गाम् इति सः प्रक्रियां करोति तदानीमेव गो अम् तदनन्तरं पठ् इत्यवस्थायामेव सः अयं गोशब्दः मया पशुपरतया चतुष्पाद पशुपरतया न प्रयुज्यते, अपितु तादृश चतुष्पाद जन्तु पशु सदृश बाहिकपरतया मया प्रयुज्यते इति प्रयोक्ता तावत् प्रथमं जानाति। बोद्धा पदनिष्पत्त्यनन्तरं निष्पन्नस्य पदस्य प्रयोगे कृते तदनन्तरमेव सः अन्वयाद्यनुपपत्ति अनुभव अनन्तरं सः जानाति इति श्रोतृविषये तत् साधु। बोद्धा तावत् प्रथममेव जानाति किल, तर्हि तत्र इत्युक्ते गो अम् इत्यवस्थायामेव मुख्यार्थ गौणार्थयोः प्राप्तयोः गौणमुख्ययोः मुख्ये कार्यसंप्रत्ययः इति न्यायेन मुख्य गो विषये एव नित्वादि कार्यं कर्तुं शक्यते।
गौणगोशब्दविषये तावत् तत्र गोतो णित् इत्यादिकं न प्रवर्तते किल। तर्हि कथं वा अयं गां पाठय इति प्रयुङ्क्ते तत्र कार्यं मुख्यगोशब्दस्य यद्यत् कार्यं तत्सर्वम् अत्र कथं वा भवितुमर्हति इति पृच्छति। गां पाठय इत्यादौ मुख्यगोपदार्थस्य पाठनकर्मत्व असम्भवेन इतः परं मया गां पाठय इति पठ् धातुः एव इतः परं प्रयुज्येत। अतः पाठनक्रियया साकं गोपदस्य वास्तविकः यः पशुरूपः अर्थः तस्य अन्वयः न भवति। किं कारणं? पशोः पाठनं न सम्भवति। अतः पशुशब्देन बाह्यिकः एव मया अभिप्रेतः इति तदानीम् एव सः जानाति कः प्रयोक्ता। मुख्यगोपदार्थस्य पाठनकर्मत्व असम्भवेन विभक्त्युत्पत्तिवेलायां विभक्ति एवञ्च प्रक्रियादशायामेव प्रयोक्तृभिः गौणार्थत्वस्य प्रतीतौ प्रयोक्तॄणां गौणार्थप्रतीतिः विद्यते। अस्य गोशब्दस्य अयं गोशब्दः तावत् बाह्यिकपरः एव, अतः गौणार्थकः एव इति सः जानाति। तादृशप्रतीतिः ज्ञानम् अस्ति तस्य। प्रयोक्तृभिः गौणार्थत्वस्य प्रतीतौ अपि एवम् अस्ति। तथापि बोद्धा कदा जानाति इत्युक्ते पदनिष्पत्त्यनन्तरम्। एवञ्च प्रयोक्तृ विषये पूर्वमेव मुख्यगौण इत्युभयोः मुख्यगौणयोः उभयोः अपि अर्थयोः ज्ञानं विद्यते। अतः तदानीमेव प्रक्रियादशायामेव इयं परिभाषा प्रवर्तते इति रीत्या वादः न युक्तः। बोद्धा तावत् अनन्तरमेव जानाति। अतः बोद्धृदृष्ट्या तावत् इयं बोद्धृदृष्ट्या लाक्षणिकस्य अर्थस्य प्रक्रिया परिनिष्पत्त्यनन्तरमेव प्राप्तिः विद्यते इति कारणात् तदानीमेव इयं परिभाषा प्रवर्तते इति स्वीकर्तव्यम्। बोद्धृभिः सर्वत्र पदस्यैव गौणार्थकत्वस्य ग्रहेण पदम् एव गौणार्थकं पदात् एव परिनिष्पन्नात् पदादेव गौणार्थस्य प्रतीतिः विद्यते बोद्धॄणाम् एवम् अस्ति। बोद्धृभिः सर्वत्र पदस्यैव गौणार्थकत्वस्य ग्रहेण। अतः बोद्धॄणां पदनिष्पत्त्यनन्तरमेव गौणार्थप्रतीतिः भवति इति कारणात् पदकार्यविषये एव इयं परिभाषा प्रवर्तते इति स्वीकर्तव्यम्। इदम् एकं प्रमाणं। तदनन्तरं भाष्यकाराणां प्रयोगः अपि अत्र अनुकूलः विद्यते। अत्वं त्वं सम्पद्यते अमहान् महान् भूतः अत्वं त्वं सम्पद्यते त्वद्भवति इति प्रयोगः भाष्यकारैः कृतः। पश्यन्तु तत्र युष्मच्छब्दस्य त्वादेशः कृतः त्वद्भवति इति प्रयोगे। त्वद्भवति कथं भवति, कथं तस्य निष्पत्तिः इत्युक्ते अत्वं त्वं सम्पद्यते इति। तर्हि त्वद्भवति इत्यत्र युष्मद्भवति इत्यवस्थायां सः युष्मच्छब्दः गौणार्थकः न तु मुख्यार्थकः। किं कारणम्? अत्वं त्वं भवति इत्यत्र यः युष्मच्छब्दवाच्यः न सः युष्मच्छब्देन उच्यते। सः तदेव किल अत्वम् इत्युक्ते युष्मच्छब्दवाच्यः नास्ति। तादृशः कश्चन त्वं भवति इत्युक्ते युष्मच्छब्दवाच्यः भवति इत्युक्ते तत्र त्वद्भवति इत्यवस्थायां युष्मच्छब्दस्य अर्थः मुख्यः नास्ति, गौणः एव। तर्हि गौण युष्मच्छब्दविषये त्वादेशः तावत् मपर्यन्तस्य इति त्वादेशः तावत् न भवितुमर्हति किल। परन्तु भाष्यकारैः त्वादेशं कृत्वा त्वद्भवति इति प्रयोगः कृतः।
तत्रापि पूर्वं यः प्रश्नः सः तत्रापि प्रसरति। पूर्वं कः प्रश्नः कृतः? प्रयोक्ता जानाति किल, किं जानाति? प्रक्रियावस्थायामेव अयं शब्दः गौणार्थकः एव इति प्रयोक्ता जानाति, बोद्धा तावत् अनन्तरं जानीयात्। अतः पूर्वं ज्ञानं विद्यते इति कारणात् पूर्वमेव गौणमुख्यपरिभाषा प्रवर्तते इति पृष्टं। गौणमुख्यपरिभाषा यदि प्रवर्तेत तर्हि त्वद्भवति इत्यत्र युष्मच्छब्दस्य त्वादेशः न कर्तुं शक्यते। भाष्यकारः अपि त्वद्भवति इति वक्तुं न शक्नुयात् भाष्यकारः, परन्तु सः तथा कृतवान्। तेन किं भवति इत्युक्ते प्रक्रियादशायां प्रातिपदिकसंस्कारवेलायाम् इयं परिभाषा न आद्रियते इति तदपि प्रमाणं भवति। तत्र महाभूतः, अमहान् महान् भूतः महाभूतः त्वद्भवति इत्यादि प्रयोगः। अमहान् महान् भूतः इति तत्र एवमेव महच्छब्दवाच्यः नास्ति, सः अमहान्, परन्तु सः महान् भूतः इत्युक्ते तत्र महच्छब्दः गौणार्थकः एव। तत्र महाभूतः इत्यत्र आत्वं क्रियते, आत्वं कृत्वा निर्दिशति भाष्यकारः। तत्र सर्वत्र पूर्वोक्तप्रश्नः आगच्छति। तथापि यदि पूर्वोक्तप्रश्नः तर्हि गौणमुख्यपरिभाषा प्रवर्तेत। यदि प्रवर्तेते तर्हि तत्र किं त्वादेशः न कर्तुं शक्यते, एवम् आत्वमपि न कर्तुं शक्यते। परन्तु आत्वं कृत्वा त्वादेशं कृत्वा भाष्यकारः निर्दिशति इत्युक्ते प्रातिपदिककार्ये अस्याः परिभाषायाः अप्रवृत्तिमेव इच्छति भाष्यकारः इति ज्ञायते। अत्वं त्वं सम्पद्यते, अमहान् महान् भूतः त्वद्भवति इत्यादि भाष्यप्रयोगे त्वाद्यादेश दीर्घादीनां करणेन च अस्य न्यायस्य पदकार्यविषयत्वमेव उचितम्। अन्यथा वाक्यसंस्कारपक्षे तेषु तदनापत्तिः। इदानीं पदसंस्कारः वाक्यसंस्कारः इति द्वौ पक्षौ वैयाकरणैः आद्रियेते। पदसंस्कारः इतः पूर्वम् उक्तः, संस्कृत्य पदानि अन्वाख्यायन्ते, तेषां यथेष्टं विनियोगः भवति इति। वाक्ये यानि यानि पदानि सन्ति तत्र एकैकमपि पदं पृथक् पृथक् संस्कृत्य तदनन्तरं तेषां सः विनियोगः, एकस्मिन् वाक्ये विनियोगः। शब्दमञ्जर्यां शब्दाः सन्ति इति मया उदाहृतं। वाक्यसंस्कारपक्षः, पदसंस्कारपक्षः। वाक्यसंस्कारः इत्युक्ते यत् वाक्यम् अस्माभिः इतः परं प्रयोक्ष्यते तस्मिन् वाक्ये यानि यानि पदानि भवन्ति तेषां युगपत् संस्कारः। गां पाठय इत्युक्ते गो, अम्, पठ्, निच्, तदनन्तरं लोट्, सिप् इत्येवं रीत्या युगपत् संस्कारः वाक्यसंस्कारः इति उच्यते। अत्र कः क्लेशः इत्युक्ते इतः परं पदसंस्कारपक्षे एव अस्माभिः किम् उक्तम्, एकस्य पदस्य परिनिष्पत्त्यनन्तरं तस्य पदस्य अन्येन पदेन साकं यदा प्रयोगः समभिव्याहारः तदानीमेव बोद्धुः कीदृशं ज्ञानं भवति, उभयोः पदार्थयोः अन्वयः भवति वा नैव भवति वा इति एतत् सर्वं सः जानीयात्। उभयोः पदार्थयोः यदि अन्वयः भवति तर्हि क्लेशः नास्ति, यदि अन्वयः न भवति तदानीं तावत् लक्षणादि उपायान् सः स्वीकरोति। एतादृश कथनं कदा भवति इत्युक्ते पदसंस्कारपक्षे। वाक्यसंस्कारपक्षे तावत् प्रथममेव प्रयोक्ता जानाति गां पाठय इति, इतः परं तावत् तत्र पठ् धातुः एव, पाठी इति धातुः एव मया प्रयुज्येत। तत्र तादृश पाठनकर्मत्वं तावत् गोपदार्थस्य न सम्भवति इति पूर्वमेव सः जानाति। अतः वाक्यसंस्कारे एव अस्याः परिभाषायाः प्रवृत्तिः इति यदि अङ्गीकुर्मः तर्हि त्वद्भवति इति भाष्यकारः निर्देष्टुं न शक्नुयात्। महाभूतः इत्यपि सः निर्देष्टुं न शक्नुयात्, परन्तु सः निर्दिष्टवान् इति कारणात् वाक्यसंस्कारपक्षे अस्याः परिभाषायाः अप्रवृत्तिमेव सः इच्छति इति ज्ञायते। अन्यथा वाक्यसंस्कारपक्षे तेषु पदेषु
तदनापत्तिः नाम त्वादेशः तदनन्तरम् आत्वम् इत्यादि न आपद्येत एकः विषयः। तदनन्तरं किञ्च शुक्लाम् इत्युक्ते कर्मनिर्दिष्टं कर्तृक्रिये च अनिर्दिष्टे इत्याद्युक्त्वा इह इदानीं गाम् अभ्याज कृष्णां देवदत्त इत्यादौ सर्वं निर्दिष्टं गामेव कर्म देवदत्त एव कर्ता अभ्याज एव क्रिया इत्यर्थकेन अर्थवत्सूत्रस्थभाष्येन कारकादिमात्रप्रयोगे योग्य सर्वक्रियाध्याहारे प्रसक्ते नियमार्थः क्रियावाचकादिप्रयोगः इत्येतत् तात्पर्यकेन सामान्यतः क्रियाजन्यफलाश्रयत्वमात्रविवक्षायां द्वितीयादीनां साधुत्व अन्वाख्यानम् इत्यर्थलाभेन पाठनक्रियान्वयकाले पदस्यैव गौणार्थत्वप्रतीतिः प्रयोक्तुः अपि। अन्यः कश्चन विषयः कः इत्युक्ते तत्र गाम् इदानीं गां पाठय इति प्रयोगः इतः पूर्वं विचारितः। प्रयोक्तुः तावत् अयं गोशब्दः मुख्यार्थपरः नास्ति गौणार्थपरः एव इति ज्ञानं प्रयोक्तुः भवत्येव भवेदेव इति अस्माभिः चिन्तितं। परन्तु तत्र अन्यः विषयः प्रदर्श्यते। प्रयोक्तुः अपि क्रियाविशेषम् आदाय एव गाम् इति सः वक्तुं शक्नुयात्। इत्युक्ते यदा गाम् इति द्वितीयान्तं पदं प्रयुङ्क्ते तदानीं पाठय इति एतादृशं तिङन्तमेव मया प्रयुज्येत इति ज्ञानं तस्य अवश्यं स्यात्। अतः तादृशज्ञानं विद्यते इति कारणात् अयं गोशब्दः गौणार्थकः एव इत्यपि सः जानीयात् इत्येवम् उक्तं किल। तथा निर्बन्धः नास्ति इति तदर्थम् एतद् वदति। किम् इत्युक्ते तत्र विवक्षितः विषयः अयमस्ति। गाम् इति द्वितीयान्तं पदं प्रयुज्यते। द्वितीयान्तं पदम् इत्युक्ते द्वितीयायाः कर्मकारकमर्थः। तर्हि गो एव कर्मकारकं। द्वितीया प्रयुज्यते इत्युक्ते गोपदार्थः कारकं स्यात् किञ्च कर्मकारकमपि स्यात्। यदि कारकं स्यात् तर्हि क्रियया साकम् अन्वयः अवश्यं स्यात्। तर्हि संस्कारवेलायामेव गो अम् इति गो प्रातिपदिकात् परत्र अम् इति प्रत्ययः यदा निक्षिप्यते प्रक्रियादशायां तदानीमेव प्रयोक्तुः ज्ञानम् अवश्यं स्यात्। कीदृशं ज्ञानं? पाठनक्रियया एव अस्य गोपदार्थस्य अन्वयः इति अवश्यं सः जानीयात्। किं कारणम् इत्युक्ते क्रियाविशेषं यदि अयं जानीयात् तदानीमेव गोपदार्थस्य तावत् कारकत्वं सम्भवति। यतः अम् प्रत्ययः कदा भवति इत्युक्ते प्रातिपदिकार्थनिष्ठकारकत्वं बोधयितुमेव प्रत्ययाः। तत्र कर्मकारकं बोधयितुं सः यदि कारकत्वं गोपदार्थे तावत् कारकत्वं विद्यते तर्हि क्रियया साकम् अन्वयः स्यात्। क्रिया इत्युक्ते तर्हि क्रियाविशेषेण साकं क्रियाविशेष एवञ्च यद्यपि शब्दः न प्रयुज्यते तथापि क्रियाविशेषं पाठनम् इति एतादृशक्रियाविशेषं मनसि निधाय एव सः अम् इत्यादि प्रत्ययान् गो प्रातिपदिकात् परत्र निक्षेप्तुं शक्नुयात्। एवञ्च पूर्वमेव तस्य किं ज्ञानमस्ति? गौणार्थज्ञानमस्ति इति केचन चिन्तयन्ति। तथा न इति कथनार्थम् अयम् अनुच्छेदः। अयं किं वदति अत्र? तथा न सामान्यतया गो इति पदार्थः कारकं कर्मकारकम् इति सामान्यतया मनसि निक्षिप्य मनसि विचिन्त्य तादृशविवक्षया अम् इति प्रत्ययेन साकं
सः गाम् इति वक्तुं शक्नोति इति वदति नागेशः अत्र। तत्र प्रमाणं भाष्यमेव प्रदर्शयति। इत्युक्ते यदा गाम् इति मया प्रयुज्यते तदानीं क्रियाविशेषस्य अवश्यं विवक्षा विद्यते। तादृशक्रियाविशेषबोधकपदं तावत् मया प्रयोक्तव्यमेव। तादृशक्रियया साकम् अस्य अन्वयः तावत् अवश्यं विद्यते इति तत्र निश्चिनुयात् कश्चन इति निर्बन्धः नास्ति। या कापि क्रिया सामान्यतया यया कयापि क्रियया साकं गोपदार्थस्य अन्वयः एवञ्च गोपदार्थः कारकमेव। किञ्च गोपदार्थस्य यया कयापि क्रियया कर्मत्वेन अन्वयः कर्मकारकं सद् अन्वेति। अतः गो कर्मकारकमेव इति विचिन्त्य अपि अम् इत्यादि प्रत्ययाः प्रयोक्तुं शक्यन्ते एव इति तदर्थं अयं वदति। किमर्थं वदति इत्युक्ते एवं यदि वयम् अङ्गीकुर्मः तर्हि गो अम् इत्यत्र गोपदार्थः गौणः एव इति ज्ञानं प्रयोक्तुः अवश्यं विद्यते एव इति उक्तवान्। अवश्यं तथा विद्यात् इति निर्बन्धः न। सामान्यतया अपि गाम् इति पदं तावत् सः उक्त्वा तदनन्तरं पाठय आनय यत्किमपि क्रियापदं वक्तुं सः शक्नोति। एवञ्च विभक्ति उत्पत्तिवेलायाम् अवश्यं गौणार्थज्ञानं स्यात् इति न निर्बन्धः इति। तर्हि प्रयोक्तुः अपि पक्षान्तरेण इतः पूर्वं तावत् प्रयोक्तुः प्रातिपदिकसंस्कारवेलायामेव प्रयोक्तुः गोप्रातिपदिकस्य गौणार्थः एव विद्यते इति सः जानीयात् इति रीत्या उक्तम्। अवश्यं जानीयात् इति, परन्तु अवश्यं जानीयात् इति न। सामान्यतया यया कयापि क्रिया अस्य गोपदार्थस्य अन्वयः इति सामान्यतया निश्चित्यापि गामिति वक्तुं शक्नुयात्। तदनन्तरं तावत् पाठय इत्यनेन यदा प्रयोगः तदानीम् आम् अत्र तावत् गौणार्थः मया विवक्षितः इति सः वक्तुं शक्नुयात् कः प्रयोक्ता अपि इति। तदर्थं भाष्यप्रयोगं सः उदाहरति। कुत्र अर्थवत् इति सूत्रे एवं भाष्यमस्ति। शुक्लाम् इत्युक्ते कर्मनिर्दिष्टं कर्तृक्रिये च अनिर्दिष्टे भाष्यवाक्यं। शुक्लाम् इदानीं सम्पूर्णं वाक्यमस्ति। गामभ्याज शुक्लां देवदत्त, गामभ्याज कृष्णां देवदत्त, किमपि अस्तु। देवदत्त कृष्णां गाम् अभ्याज इति अस्ति वाक्यं। प्रयोक्ता कदाचित् एतत् सम्पूर्णं वाक्यम् अनुक्त्वा कश्चन शुक्लाम् इति वदति। तदानीं बोद्धुः कीदृशज्ञानं भवति इति पृष्टे शुक्लाम् इत्युक्ते कर्मकारकं भवता निर्दिष्टं, परन्तु कर्ता कः क्रिया का इति न निर्दिष्टम् इति भवति जिज्ञासा। शुक्लाम् इत्युक्ते कर्मनिर्दिष्टं कर्तृक्रिये च अनिर्दिष्टे एवं बहु पृच्छति। देवदत्त इत्युक्ते कर्ता निर्दिष्टः कर्मक्रिये च अनिर्दिष्टे एवं रीत्या सः बहु वादान् करोति महाभाष्ये अर्थवत्सूत्रे। तदनन्तरम् अन्ते किं वदति? गाम् अभ्याज कृष्णां देवदत्त इति सम्पूर्णं वाक्यं वदति। इदानीं किं सर्वं निर्दिष्टं। गामेव कर्म इत्युक्ते गौः एव कर्मकारकं, देवदत्त एव कर्ता, देवदत्तः एव कर्ता, अभ्याज एव क्रिया, अभ्याजनव्यापारः एव क्रिया इत्यर्थकेन अर्थवत्सूत्रस्थभाष्येन अर्थवत्सूत्रे एवं भाष्यं विद्यते। तेन किं ज्ञायते? कारकादिमात्रप्रयोगे योग्य सर्वक्रियाध्याहारे प्रसक्ते। तर्हि पश्यतु, क्रियाविशेषेण साकं यदा कस्यचित् प्रातिपदिकार्थस्य अन्वयः तदानीमेव कर्मकारकं वा सः प्रातिपदिकार्थः कर्मकारकं वा कर्तृकारकं वा करणकारकं वा इति निश्चेतुं शक्नुमः। तदनन्तरमेव विभक्तिप्रत्ययस्य उत्पत्तिः। यावत्पर्यन्तं क्रियापदं न प्रयुज्यते, तिङन्तं न प्रयुज्यते, तावत्पर्यन्तं प्रातिपदिकात् परत्र प्रत्ययः नोत्पद्यते इति न तत्र भाष्यविचारः अस्ति। गाम् इति पृथक् अपि प्रयोक्तुं शक्यते, शुक्लाम् इति पृथक् प्रयोक्तुं शक्नुमः,
अभ्याज इति पृथक् पृथक् प्रयोक्तुं शक्नुमः तथा प्रयोगः भवति ज्ञानमपि भवति तदनन्तरं जिज्ञासा भवति शुक्लाम् इत्युक्ते शुक्लपदार्थः कर्मकारकम् इति ज्ञानं भवति परन्तु यदि शुक्लपदार्थः कर्मकारकं तर्हि क्रिया का कर्ता कः इत्येवं विवक् इत्येवं जिज्ञासा भवति इत्येव पृष्टम् उक्तं तत्र भाष्ये यदि तत्र यावत्पर्यन्तं क्रियापदं न प्रयुज्यते तावत्पर्यन्तं तावत् प्रातिपदिकार्थनिश्चयः नास्ति इति कारणात् विभक्तिप्रत्यय उत्पत्तिः एव न भवति इति यदि चिन्तयामः तर्हि गाम् इति पृथक् वक्तुं न शक्नुमः परन्तु गाम् इति वदति भाष्यकारः तस्मात् बोधः भवति तदनन्तरं कर्तृजिज्ञासा कर्मजिज्ञासा इत्यादि क्रियाजिज्ञासा इत्यादिकं भवति इत्युक्तत्वात् पृथक् प्रयोगः भवितुम् अर्हति इति ज्ञायते भवतु पृथक् प्रयोगः भवतु नाम परन्तु तत्र कया क्रियया साकम् अस्य गाम् इति शुक्लां वा गां वा भवतु कया क्रियया साकं गाम् इत्यत्र गोपदार्थस्य अन्वयः इति अपेक्ष्यते किल किमर्थं वा गाम् इत्यत्र गोपदार्थस्य कर्मत्वं क्रियाविशेषेण केन क्रियाविशेषेण साकम् अस्य अन्वयः एवं च क्रियाविशेषेण साकम् अन्वयनिश्चय अनन्तरमेव अस्य कारकत्वं कर्मत्वं च भवति इति पृष्टे तदानीं वदति न यदि एवं तर्हि गाम् इति वक्तुं सः न शक्नुयात् क्रियाविशेषं निश्चित्य क्रियाविशेषबोधकं तिङन्तं पदं प्रयुज्य ततः परमेव गाम् इति सः प्रयोक्तुं शक्नुयात् अथवा क्रियाविशेषसमर्पकतिङन्तेन सहैव गामभ्याज इति सः प्रयोक्तुं शक्नुयात् इति यदि सत्यं तर्हि सः गाम् इति पृथक् वक्तुं न शक्नुयात् परन्तु शक्नुयात् इत्येव किल भाष्यकारः वदति तेन किं ज्ञायते यदा तावत् एवं तिङन्त् एवं विभक्त्यन्तं पदं प्रयुज्यते अथवा गाम् इति द्वितीयान्तं पदं प्रयुज्यते तदानीं सर्वाः इत्युक्ते गोपदार्थस्य यया यया क्रियया साकम् अन्वेतुं योग्यता विद्यते ताः सर्वाः अपि क्रियाः उपस्थिताः भवेयुः गाम् इत्युक्ते श्रोतुः एवं ज्ञानं भवति अयं तावत् गाम् आनय इति वदति वा इति वदेद्वा गां पाठय इति वदेद्वा गां पश्य इति वदेद्वा गां ताडय इति वदेद्वा इति तत्र यस्यां यस्यां क्रियायां गोपदार्थस्य कर्मत्वेन अन्वयः सम्भवति ताः सर्वाः अपि क्रियाः अथवा तत्र बहवः क्रियाः उपस्थिताः भवेयुः तदानीम् अभ्याज इति प्रयुक्ते अवशिष्टाः सर्वाः अपि क्रियाः तत्र निवर्तिताः भवेयुः एवं रीत्या नियमार्थमेव इतरपदानां प्रयोगः इति भाष्यमस्ति सूत्रस्थभाष्येन कारकादिमात्रप्रयोगे कारकादिमात्रप्रयोगः नाम कारकबोधविभक्त्यन्तपदप्रयोगः कारकादिमात्रप्रयोगे योग्यसर्वक्रिया अध्याहारे प्रसक्ते एवञ्च गामित्येव उक्तवान् क्रिया विशेषबोधकं तिङन्तं पदं न प्रयुक्तवान् अतः सर्वाः अपि योग्याः क्रियाः तत्र अध्याहृताः भवेयुः प्रसक्ते नियमार्थः तर्हि न अभ्याजनमेव कर्तव्यं न तु ताडनम् इति अभ्याजशब्दप्रयोगः नियमार्थः क्रिया नियमार्थः क्रियावाचकादिप्रयोगः इत्येतत् तात्पर्यकेन एतत् प्रकृतभाष्यस्य तात्पर्यं विद्यते तेन किं फलति सामान्यतः क्रियाजन्यफलाश्रयत्वमात्रविवक्षायां द्वितीयादीनां साधुत्व अन्वाख्यानं पूर्वमुक्तमेव गामित्युक्ते प्रथमं तावत् अं प्रत्ययः अम् इति कारकविभक्तिप्रत्ययः तर्हि गो पदार्थः गो इति प्रातिपदिकार्थः प्रथमं कारकं स्यात् कारकं नाम क्रियान्वयी कारकं क्रियया साकम् अन्वयः यस्य विद्यते स एव कारकं क्रियया इत्युक्ते का सा क्रिया इति जिज्ञासा तर्हि क्रियाविशेषः प्रयोक्तव्यः
क्रियाविशेषबोधकं पदं प्रयोक्तव्यम् एवञ्च तादृशक्रियया साकम् अस्य अन्वयः विद्यते अस्य प्रातिपदिकार्थस्य अन्वयः विद्यते इति कारणात् प्रथमं कारकत्वं तदनन्तरं तावत् ईप्सिततमत्वेन अन्वयः विद्यते इति कारणात् कर्मत्वम् इत्येतदुभयं निश्चित तदनन्तरं एव द्वितीयाविभक्तिप्रत्ययस्य द्वितीयाविभक्तेः उत्पत्तिः साधुः भवितुमर्हति इतिवत् इतः पूर्वं कश्चन पृष्टवान् तथा नास्ति तद्वदति क्रियाजन्य सामान्यतः क्रियाजन्य फलाश्रयत्वमात्र विवक्षायां सामान्यतः या कापि क्रिया कर्मकारकं नाम किं क्रियाजन्य फलस्य यः आश्रयः स एव कर्मकारकं पचति तण्डुलं क्रिया पच् धातुः पच् धात्वर्थः कः इत्युक्ते अधिश्रयणादि अधश्रयणान्त व्यापारः तादृशव्यापारजन्यं फलं किम् इत्युक्ते विक्लित्तिः तादृशविक्लित्याश्रयः कः इत्युक्ते तण्डुलः एवञ्च क्रियाजन्य फल आश्रयत्वमेव कर्मत्वं तर्हि गाम् इति यदि अयं वदति कश्चन प्रयोक्ता तर्हि वस्तुतः क्रियाविशेषज्ञानम् अस्य अवश्यं स्यात् तदनन्तरमेव क्रियाविशेषजन्यफल आश्रयत्वं गाम् इत्यत्र गोपद प्रातिपदिकार्थे अस्ति इति कारणात् अम् इति प्रयोगः साधुः भवितुमर्हति इतिवत् कश्चन चिन्तितवान् तद् असाधु तस्य आवश्यकता नास्ति क्रिया सामान्यतः क्रियाजन्यफलाश्रयत्वमात्र विवक्षायां या कापि क्रिया भवतु यस्यां कस्यामपि क्रियायाम् अयं प्रातिपदिकार्थः कर्मकारकम् इति विवक्षया अपि सामान्यविवक्षया अपि द्वितीया विभक्त्यादीनाम् उत्पत्तिः अङ्गीक्रियते सामान्यतः क्रियाजन्यफलाश्रयत्वमात्र विवक्षायां द्वितीयादीनां साधुत्व अन्वाख्यानं कुत्र कथम् अनेन भाष्येन एवं सिद्ध्यति इत्यर्थलाभेन इत्यर्थलाभः कस्मात् भवति एतत् तात्पर्यकेन भाष्येन एतादृश अर्थलाभः भवति लाभेन पाठनक्रियान्वयकाले पदस्यैव गौणार्थत्व प्रतीतिः प्रयोक्तुः अपि एवञ्च प्रयोक्तुः सदा यदा तावत् गो इति प्रातिपदिकात् परत्र अम् इति प्रत्ययं निक्षिप्य कार्यं करोति तदानीं तस्याम् अवस्थायां प्रयोक्तुः प्रातिपदिकार्थः मुख्यार्थः वा गौणार्थः वा इति निश्चयः अवश्यं स्यात् एवञ्च यदि इतः परं तावत् गौणार्थः विवक्षितः तर्हि पूर्वमेव तस्य ज्ञानम् अवश्यं स्यात् यदि गौणार्थज्ञानं स्यात् तदानीमेव परत्र प्रत्ययादीनाम् उत्पत्तिः भवति इतिवत् यत् पृष्टं तदसाधु तद्विना क्रिया सामान्यजन्यफलाश्रयत्वम् अत्र विद्यते इति मत्वा गो इति मुख्यार्थमेव आदाय यदा क्रिया सामान्यजन्यफलाश्रयत्वं तदानीं मुख्यार्थः एव भवति एवञ्च मुख्यार्थमादाय एव गाम् इत्यत्र गो इति प्रातिपदिकात् परत्र अम् प्रत्ययम् उत्पाद्य प्रक्रियां कर्तुं सः शक्नोत्येव अतः प्रयोक्तुः अपि पदान्तरेण साकं यदा प्रयोगः तदानीमेव गौणत्वप्रतीतिः अथवा गौणत्वविवक्षा भवितुम् अर्हति पूर्वमेव स्यात् इति न द्वितीया पाठनक्रियान्वयकाले पदस्यैव गौणार्थत्वप्रतीतिः एवञ्च गौणार्थत्वप्रतीतिः कुत्र भवति पदे एव भवति पदस्यैव गौणार्थत्वप्रतीतिः प्रयोक्तुः अपि एतन्मूलकः एव अभिव्यक्तपदार्थाः इति श्लोकोऽपि पदकार्यविषयकः एवञ्च शास्त्रार्थः इत्युक्ते शास्त्रार्थः कुत्र कर्तव्यः इत्युक्ते लोकप्रसिद्धाः ये अर्थाः सन्ति तादृश अर्थबोधकाः ये शब्दाः सन्ति तेषु एव किं शास्त्रकार्यं कर्तव्यम् इत्युक्ते प्रसिद्धार्थमादाय एव शास्त्रकार्यं सर्वं कर्तव्यम् इति वदति अयं श्लोकः अस्ति अभिव्यक्तपदार्थाः ये स्वतन्त्राः लोकविश्रुताः शास्त्रार्थस्तेषु कर्तव्याः शब्देषु न तदुक्तिषु इति विद्यते ये शब्दाः स्वतन्त्राः सन्ति लोकविश्रुताः सन्ति अभिव्यक्तपदार्थाः सन्ति ये शब्दाः स्वतन्त्राः इत्युक्ते
गौः इत्युक्ते एव गौः इत्युक्ते यः अर्थः बोध्यते, गौः इत्युक्ते यः अर्थः लोके विश्रुतः अस्ति, गोशब्दात् यः अर्थः अभिव्यक्तः अस्ति, एवञ्च तादृश अभिव्यक्तपदार्थकः गोशब्दः विद्यते किल, तस्मिन्नेव शब्दे शास्त्रकार्यं कर्तव्यम् इत्युक्ते प्रसिद्धम् अर्थम् आदाय एव शास्त्रकार्यं कर्तव्यम् इति विद्यते। तदेव गौणमुख्ययोः मुख्ये कार्यसम्प्रत्ययः इत्युक्तम्। ये शब्दाः अभिव्यक्तपदार्थाः लोकविश्रुताः स्वतन्त्राः तेषु शब्देषु शास्त्रार्थः कर्तव्यः इति अस्ति। ध्वनितं चेदं सर्वादीनि इति सूत्रे, सर्वादीनि सर्वनामानि इति सूत्रे अयं विषयः ध्वनितः अस्ति। इतः परं समनन्तर अधिवेशने पश्यामः। श्रीगुरुभ्यो नमः।